ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु शैक्षिकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य 15 पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अस्मिन् 15 पाठे वयं सर्वादौ तत्र सूत्रं पठितवन्तः प्रावृष एण्यः इति। तत्र कालाधिकारः प्रवर्तमानः वर्तते। कालाधिकारे वयं स्मः इत्यपि जानीमः। कालाठिम् इत्यतः च तस्य आरम्भः कृत एव वर्तते। तत्र नाम प्रावृष इत्यस्मात् शब्दात् एण्य इति प्रत्ययः भवति। प्रावृष इति कालवाचकात् शब्दात् शैषिकः एण्य इति प्रत्ययः। प्रावृषेण्यः इति रूपं तत्र अस्माभिः साधितं। ततः परं तत्र सूत्रं पठितम् अस्माभिः वर्षाभ्यष्ठक् इति। वर्षाभ्यष्ठक् इत्यत्र तत्र वर्षा इति कालवाचकात् शब्दात् शैषिकः अर्थः वर्षासु साधुवार्षिकं वासः इत्यस्मिन् अर्थे तत्र साध्वर्थे कुतः कालात् साधुपुष्पत्पच्यमानेषु इति साध्वर्थे अस्माभिः ठक् प्रत्ययः पठितः। वार्षिकम् इति रूपं तत्र साधितम्। वार्षिकं वासः। वासः इति नपुंसकलिङ्गे अपि भवति वस्तुतः। यतोहि तत्र परन्तु तत्र अर्थभेदः नाम भिन्नः अर्थः कः नाम एकः तु आवासार्थे वासशब्दः उपयुज्यते तन्न एकं तत्र वासस् इति शब्दः नपुंसकलिङ्गे अपि विद्यमानः भवति। वासः वाससि वासांसि एवं रीत्या तत्र तस्य रूपं भवति। अतः वार्षिकम् इत्यस्य विशेष्यं भवति वासः। अतः रूपं तु अस्माभिः तत्र वार्षिकम् इति साधितं। समीचीनं। ततः तत्र अग्रे अस्माभिः पठितं सूत्रम् अग्रिमं पठितं तत्र सर्वत्राण च तलोपश्च इति। तस्मिन् सूत्रे तस्य अर्थः दृष्टः। हेमन्तात् अण स्यात् तलोपश्च वेदलोकयोः। नाम सर्वत्र नाम लोके अपि वेदे अपि इति। चकारात् पक्षे ऋत्वण नाम पक्षे ऋत्वण अपि भवति इति। ऋत्वणपक्षे तलोपोऽपि न भवति इत्यपि विशिष्टः सिद्धान्तः ज्ञातः। तत्र तन्नाम हैमनं हैमन्तम् इति रूपद्वयम् अस्माभिः साधितम्। ततः च परं तत्र सूत्रम् अस्माभिः पठितं सायञ्चिरं ब्राह्णे प्रगेद्य वेभ्यश्च्युतिलौ तुट्च इति। इदं सूत्रं पठ्यमानं वर्तते। एवं किल सायम् इत्यादिभ्यः चतुर्भ्यः नाम ये 4 शब्दाः सूत्रे पठिताः। किञ्च अव्ययानि तु बहूनि सन्ति। तेभ्यश्च कालवाचिभ्यः नाम कालवाचकाः एव ते अपेक्षिताः। ते अत्र विद्यमानाः 4 शब्दाः अथवा तानि अव्ययानि अथवा तत्तदव्ययम्। ट्युटिलौ स्तः नाम ट्यु अपि च ट्युल् इति एतौ प्रत्ययौ भवतः। तयोस्तुट् च तयोः तुडागमोऽपि भवति इति। तत्र अर्थः अस्माभिः दृष्टः।
पुनः तत्र सिद्धान्तः अपि पठितः यत् तुटः प्रागेव तत्र अनादेशः भवति। अनद्यतने लुट्, अनद्यतने लङ् इत्यादि निर्देशात्। एवं किल। तत्र सायन्तनम् इति उदाहरणम् अस्माभिः साधितं। तत्रैव विचारः अग्रे क्रियमाणः वर्तते। सायं चिरम् इति सूत्रे प्रथममेव तत्र श्रूयते खलु सायम् इति। तत्र च अस्माभिः तदेव सायं जातः सायं भवः इत्यादिषु अर्थेषु अथवा साये भवम् इति विग्रहे तत्र तदेव काराट्ठञ् इति ठञ् प्रबाध्य सायं चिरं प्राण्णः प्रगेव्य विभ्यष्टिरुतुट् च इत्यनेन सूत्रेण तत्र यु प्रत्ययः नाम ट्युलः अपि यु अवशिष्यते, ट्योः अपि यु एव अवशिष्यते। लितकरणस्य स्वरे एव तत्र भेदः भवति तावदेव। ततः तदेव सायं त न मकारस्य अनुस्वारः परसवर्णत्वात् तत्र नकारः अपि च विकल्पेन तत्र परसवर्णत्वे सति वापदान्तस्य इत्यनेन नकारोऽपि लभ्यते अनुस्वारोऽपि लभ्यते। सायन्तनं सायतनम् इति रूपं सिद्धं भवति। एवं खलु। तत्र व्याख्यायाः तत्र गतपाठस्य अन्ते पङ्क्तिः इत्थं च पठिता। अनद्यतने इत्यादि निर्देशादिति आदिना घकारतनेषु इत्यत्र तनेति ग्राह्यम् इति। तत्र निर्देशः यः दत्तः यत् प्रकृते तुटः प्रागेव अनादेशो भवति इति यत् अस्मिन् विषये यः निर्देशः तत्र कृतः तस्मिन् विषये इदमुक्तं सायन्तनमिति इति। तत्र कथयति व्याख्याता शो अन्तकर्मणि इति धातोः घञ् सायशब्दः दिवसावसाने रूढः इति। सायशब्दः कश्चन कस्मात् धातुः शो अन्तःकर्मणि शो इत्यत्र विद्यमानः यः षकारः तस्य तावत् तत्र सत्वं भवति, सकारादेशो भवति, सो इति भवति। सो घञ् घञः अवशिष्यते। एवं किल। तत्र धातोः आदेच उपदेशे अस्ति इत्यनेन आत्वं भवति। ओकारस्य आ इति आगच्छति। सा अ आतो युक्चण् कृतोः इत्यनेन युगागमः भवति। सा यु अ सा य इति रूपं सिद्धं भवति। कथयति दिवावसाने रूढः नाम अयं शब्दः दिवावसाने रूढः भवति। एवं खलु। अपि च अत्र किञ्चित् मध्ये इदं वक्तुम् इच्छामि। अस्य शब्दस्य आरम्भात् अस्माकम् अग्रिमस्य पाठस्यापि आरम्भः भवति। षोडशः एषः अग्रिमः पाठः अधुना अस्य शैक्षिकप्रकरणस्य आरब्धः भवति। तदपि वयम् अत्र अवधानं कुर्यामः। भवतु नाम। आम्, तर्हि सायशब्दः साधितः। कथयति व्याख्याता दिवसावसाने रूढः नाम दिवसावसानार्थे। दिवसावसानं नाम सन्ध्याकालः। एवं खलु। तावत्पर्यन्तं तत्र दिनस्य अवसानं वयं जायमानं पश्यामः। कथयति तस्मात् ट्युट्युलौ नाम ट्युप्रत्ययः ट्युल् प्रत्ययश्च यु अवशिष्यते। कथयति तयोरनादेशे तुट् किं जातं साय यु साय अन साय त् अन तुट् टित् टित्वात् आद्यवयवः साय त् अन सायतन प्रकृतेर्मान्तत्वं निपात्यते। प्रकृतिः या वर्तते प्रकृतिः का साय इति शब्दः प्रकृतिः तस्याः मान्तत्वं नाम मकारान्तत्वं निपात्यते सूत्रे पाठसामर्थ्यात् सायं चिरम्
इत्येवं रीत्या। एवं किल। अतः सायं तन अग्रिमप्रक्रिया अस्माभिः दृष्टा एव। मकारस्य अनुस्वारः विकल्पेन परसवर्णे सति नकारयुक्तः प्रयोगः सायन्तन इत्यपि लभ्यते। सायन्तन इति अनुस्वारयुक्तः प्रयोगोऽपि लभ्यते। एवं किल। अग्रे कथयति यत्तु सायमिति स्वरादिपठितम् अव्ययम्। स्वरादिषु अपि सायम् इति मकारान्तम् अव्ययं पठ्यते। तस्य अव्ययत्वादेव ट्युटिलौ सिद्धौ। तस्य तु अव्ययत्वादेव नाम सूत्रे अव्ययेभ्यः इति खलु उच्यते इति किल उच्यते। तर्हि नाम द्विविधः अयं शब्दः। साय इति शब्दः अनव्ययरूपः, सायम् इति च शब्दः अव्ययरूपः। अर्थः समानः एव। अपि च साय इति शब्दः यः, सः शब्दः नाम साय इति शब्दः तु यः अस्माभिः शो अन्तःकर्मणि इत्यस्मात् शो अन्तःकर्मणि इति धातोः घञि सति साधितः, सः तु पुल्लिङ्गे। सः शब्दः तु पुल्लिङ्गे। दिनान्तः इत्यपि तस्य अर्थः भवति, बाणः इत्यपि तस्य अर्थः भवति। एवं किल। अतः तत्र सायन्तनम् इति रूपं द्विधा साधयितुं शक्यते। प्रकृते तु अनव्ययभूतः सायशब्दः यः अस्माभिः स्वीकृतः, तस्मात् ट्युटुलोः कृतयोः तयोः अनागमे मान्तत्वनिपातने च सति किञ्च सायम् इति यत् स्वरादिषु पठ्यते तस्मादपि ट्यु वा ट्युल् वा तस्य अनादेशे सति ततः तुडागमे सति तत्रापि सायन्तन इति रूपं सिद्ध्यति। परन्तु तत्तु सूत्रे अव्ययेभ्यः इति यत् पठितम् एतेन वचनेन एव सिद्ध्यति। नाम यत् कुतः अव्ययत्वं तस्य वर्तते। स्वरादिगणपठितानां शब्दानाम् अव्ययत्वं भवति खलु। स्वरादिनिपातमव्ययम् इत्युक्तत्वात्। परन्तु सायञ्चिरम् इत्यत्र पृथक्तया सायम् इति यत् सूत्रे पठितं सम्यक्, तत्र एतादृशी शङ्का तु न कर्तव्या। का नाम सायम् इति अव्ययं भवत्येव, अतः अव्ययत्वादेव ट्युः वा ट्युल् वा तस्य च अनादेशे सति तुडागमोऽपि वा सिद्ध्यति एव। अतः सायम् इति पृथक् कुतः ग्रहणम् इति चेत् सायम् इति अव्ययादेव केवलात् ट्युटिलौ भवतः इति न, अनव्ययभूतः यः साय इति शब्दः वर्तते तस्मादपि ट्युटिलौ तयोश्च तुडागमः भवतु। एतदर्थं तत्र सायम् इति शब्दस्य मान्तस्य नाम मान्तत्वेन निपातनपूर्वकं पाठः सूत्रे कृतः सम्यक् इति भावः। अग्रिमम् उदाहरणं पश्यामः। चिरन्तनम् इति कथं विग्रहः? चिरे भवम्। एवं खलु। तत्र चिर इति सप्तम्यन्तात् ठयः प्राप्तिः आसीत्, परन्तु तत्प्रबाध्य सायं चिरं ब्राह्णे प्रगे व्यवेभ्यश्च्युटिलु तुट इत्यनेन सूत्रेण ठयं प्रबाध्य ट्यु अपि च ट्युल् तस्य अनादेशे सति तुडागमः खलु। व्याख्याता कथयति अत्रापि प्रकृतेर्मान्तत्वं निपात्यते। चिरशब्दः अपि अव्ययभूतः न। एवं खलु। तत्र प्रकृतिः चिर इति शब्दः तस्य मान्तत्वं सूत्रे निपात्यते, चिरम् इत्युच्यते खलु। तर्हि तत्र किं चिरम् अपि च तन, चिरं तन नकारस्य अनुस्वारे सति चिरं तन
इति रूपं तत्र सिद्धं भवति। समीचीनम्। तत् अपि च विकल्पेन नकारयुक्तमपि रूपं भवितुमर्हति। चिरन्तनं कुतः? यतः तनम् इति स्वादिप्रत्ययः, स्वादिप्रत्यये परतः अस्य स्वादिष्व सर्वनामस्थाने इत्यनेन चिरम् इत्यस्य पदत्वं भवत्येव खलु। अथवा प्रत्ययलक्षणत्वं समाश्रित्यापि पदत्वं भवितुम् अर्हत्येव। एवं किल। ततः अग्रे उच्यते अस्मादेव लिङ्गात् चिरम् इत्यस्य अव्ययेषु पाठः अप्रामाणिकः इति गम्यते। नाम अस्मादेव लिङ्गात्, नाम केचन जनाः चिरमिति शब्दम् अव्ययेषु पठन्ति। नाम स्वरादिगणस्य आकृतिगणत्वात् वा, नाम साक्षात् नापि पठितः स्यात् गणादिषु चिर इति शब्दः अथवा चिरम् इति शब्दः अव्ययत्वेन नापि पठितः स्यात्, परन्तु केचन अव्ययेषु पाठं मन्वते, परन्तु सः न प्रामाणिकः। कुतः? अस्मादेव लिङ्गात्। किं लिङ्गं? प्रकृतसूत्रे चिरम् इति ग्रहणं खलु कृतं, तदेव लिङ्गं भवति। यदि चिरम् इति ग्रहणे चिरम् इत्यस्य अव्ययत्वं स्यात् तर्हि तु सूत्रे अव्ययेभ्यः इति वचनेन एव ट्युटुलौ तयोश्च तुडागमः सिद्ध्यति स्म अनादेशे सति। तर्हि पृथक्तया चिरम् इति शब्दस्य पठनस्य प्रयोजनमेव न भवति स्म। अतः उच्यते नाम ये अव्ययेषु परिगणयन्ति चिरम् इति शब्दं, तत्र अव्ययेषु पाठं मन्वते, तादृशः पाठस्तु अप्रामाणिकः इति गम्यते। नाम इति अवगम्यते प्रकृते चिरम् इति ग्रहणेन। कुतः? ऋषेः व्यवहारः सः। ऋषिणा तस्य अनव्ययत्वं पृथक्तया ग्रहणं कृत्वा अपि अत्र ज्ञापितं वर्तते इति। समीचीनम्। अग्रे तत्र उच्यते प्राह्णेतनम् इति। सायं चिरं प्राह्णे इति अस्ति खलु अग्रे प्राह्णे इति। परन्तु ततः पूर्वं किं कथयति? मूले पश्यन्तु, प्राह्णप्रगयोः एदन्तत्वं निपात्यते इति। एवं खलु। नाम अनयोः, नाम प्राण् इति एकः शब्दः अकारान्तः, प्रग इति अपरः शब्दः अकारान्तः। प्रकृतसूत्रेण एव ट्यु अपि च ट्युल् इति प्रत्ययद्वययोगे अनयोः शब्दयोः एदन्तत्वं निपात्यते। अतः प्राह्णे प्रगे इति तत्र श्रूयते। प्राह्णेतनं प्रगेतनम् इत्यत्र एकारः श्रूयते इत्यर्थः। समीचीनं। तर्हि प्राह्णेतनम् इति रूपम् आदौ साधनीयं। तत्र कथयति व्याख्याता प्राह्णः सोढः अस्य इति विग्रहः। नाम एवं रीत्या तत्र विग्रहः उच्यते। एवं खलु। तर्हि एवं विग्रहं विधाय तद् प्राह्णसु अग्रे कथयति तदस्य सोढम् इत्यर्थस्य निर्देक्ष्यमाणत्वात्। अयम् अर्थः अग्रे वक्ष्यते, अतः सः अर्थः अत्र स्वीकृतः। सः निर्देक्ष्यते, तस्य निर्देशः अग्रे करिष्यते। अतः प्राह्णः सोढः अस्य, नाम प्रातःकालः यः वर्तते सः सोढुं योग्यः यस्य, सः प्राह्णे अथवा तत् प्राह्णे तनम् इति। तर्हि प्राह्णः सोढः अस्य इत्यस्मिन् अर्थे प्राह्ण इति प्रथमान्तात्, अर्थात् प्राह्णसु इत्यस्मात् सायं चिरं प्राह्णे प्रगेव्येभ्यश्टिडिलौतुर्च इत्यस्मात् सूत्रात् ट्यु अपि च ट्युल् अपि च तस्य अनादेशे सति तुडागमः प्राह्णे अपि च एदन्तत्वमपि एतेनैव सूत्रेण निपात्यते। प्राह्णे तन सु अं पूर्वरूपादिकं विधाय प्राह्णे तनम् इति रूपं भवति तत्र सिद्धम्। समीचीनं। तत्र कथयति व्याख्याता किं पश्यन्तु।
प्राण्हे जातः इत्याद्यर्थे तु यदि एवं रीत्या अर्थः स्वीक्रियेत नाम प्राण्हे जातः इत्याद्यर्थे तु घकारतनेषु कालनाम्नः इति अलुकैव एदन्तत्वं सिद्धं सम्यक् नाम यदि एतादृशः विग्रहः क्रियते प्राण्हे जातः प्राण्हे तनः तादृशोऽपि विग्रहः भवितुम् अर्हति तर्हि तत्र एदन्तत्वं निपातनीयम् इति नास्ति तत्र तु घकालतनेषु कालनाम्नः इत्यनेन अलुक् विधीयते यश्च अलुक् अस्माभिः अलुक् समासप्रकरणे पठितः एवं किल अतः अलुकैव एदन्तत्वं सिद्धं नाम अलुका घकारतनेषु इत्यनेन सप्तम्याः अलुक् भवति अतः एकारः तत्र नाम प्राण्ह ङि प्राण्ह इ गुणः प्राण्हे एकारः तत्र अलुका एव तत्र श्रूयते इति प्रकृते तु तदस्य सोढमिति भिन्नः अर्थः स्वीकृतः अतः एदन्तत्वं तस्य निपात्यते तत्र घकारतनेषु कालनाम्नः इत्यस्य प्रवृत्तिः न भवति तदस्य सोढम् इत्यस्मिन् अर्थे गम्यमाने इत्यर्थः एवं किल अग्रिमं रूपं प्रगेतनम् इति कथयति प्रगच्छतीति प्रगः इति न एवं किल प्रकृष्टतया गच्छति इति वा कथञ्चित् तस्य तत्र प्रसङ्गानुरोधेन अर्थः ग्राह्यः प्रगच्छति इति प्रगः तस्मिन् जातः इत्यादिः अथवा तस्मिन् जातादिः इत्यर्थः इत्यस्मिन् अर्थे तत्र तद् प्रग इति सप्तम्यन्तात् तत्र तन्नाम ट्यु प्रत्ययः अथवा ट्युल् प्रत्ययः अनादेशे सति तत्र तयोः तुडागमः भवति अपि च तदेव सायञ्चिरं प्राण्हे प्रगेवेभ्यष्ट्युलौ तृच इत्यनेन तत्र एदन्तत्वनिपातनमपि ज्ञेयम् अतः प्रगेतन सु अं पूर्वरूपादिकं विधाय प्रगेतनम् इति रूपं तत्र सिद्धं भवति अग्रे व्याख्याता किं कथयति तत् पश्यन्तु यत्तु प्रगे इति अव्ययम् एदन्तं प्रातः इत्यर्थे तस्य तु अव्ययत्वादेव सिद्धं नाम तस्य तु अव्ययत्वादेव सिद्धिर्जायते इति यस्य अव्ययत्वं नास्ति तादृशशब्दादपि प्रगेतनमिति रूपं सिद्धं भवतु तदर्थं प्रकृते प्रगे इति एदन्तत्वनिपातपूर्वकं शब्दः पठितः सूत्रे तदस्य सोढम् इत्यादिषु अर्थेषु अपि तस्य प्रवृत्तिः भवतु ट्युटिलोः प्रवृत्तिः भवतु तुडागमः च भवतु प्रगेतनमिति भिन्नार्थे अपि च अव्ययभिन्ने शब्दे स्वीकृते अपि रूपं सिद्धं यथा स्यात् तदर्थं प्रकृते प्रगेतनम् इत्युच्यते इत्यर्थः सम्यक् इति एतावता सायं चिरं प्राण्हे प्रगे इति शब्दचतुष्टयम् आदाय तत्र उदाहृतम् एवं खलु इदानीं नाम एतेषु नाम एतत् शब्दचतुष्टयम् अनव्ययभूतम् अनयोः तत्र सायम् अपि च प्रगे इति द्वयम् अव्ययमपि वर्तते परन्तु तयोः तु अव्ययेभ्यः इति सूत्रे विद्यमानात् वचनादेव सिद्ध्यति परन्तु अनव्ययभूतौ अपि तौ शब्दौ स्तः इति कृत्वा प्रकृते तयोः पाठः अपि च भिन्नानि प्रयोजनानि अपि अस्माभिः तत्र पर्याप्तानि लक्षितानि इदानीं कथयति अव्ययेभ्यः उदाहरति नाम सायं चिरं प्राण्हे प्रगे एतेषाम् उदाहरणं प्रदाय अव्ययेभ्यः इति उक्तं खलु सायं चिरं प्राण्हे व्ययेभ्यः नाम प्राण्हे अव्ययेभ्यः इति अतः अव्ययेभ्यः इदानीम् उदाहरणम् अग्रे प्रस्तौति इति समीचीनं तत्र कथयति दोषातनम् इति
कथयति दोषा इति आकारान्तम् अव्ययं रात्रौ सम्यक्। तर्हि कथं विग्रहः? दोषाभवं दोषाजातम् इत्यादि अर्थे। दोषा इत्यस्मात् ट्यु वा ट्युल् वा तस्य अनादेशे सति तुडागमः। दोषा तन सु अं पूर्वरूपं दोषातनं। स्त्रीलिङ्गे टित्वात् ङि भविष्यति सर्वत्रापि। एवं खलु सायन्तनी चिरन्तनी प्राह्णेतनी प्रगेतनी दोषातनी दिवातनी एवं रीत्या अग्रे इतरत्रापि तथा अवगन्तव्यम्। एवं खलु अग्रे कथयति दिवातनं मूले उक्तं खलु दिवातनं तत्र कथयति दिवा इति आकारान्तम् अव्ययम् अह्नि दिवा दिवसार्थे इदम् अव्ययं वर्तते आकारान्तं। तर्हि तत्रापि दिवा इत्यस्मात् शब्दात् दिवाभवं दिवाजातम् इत्यस्मिन् अर्थे तत्र ट्युः वा ट्युल् वा तस्य अनादेशे सति तुडागमः दिवातनम् इति रूपं सिद्धं भवति। एवमेव वयम् अन्यानि अपि अव्ययानि यदि पश्यामः तर्हि तेभ्यः अव्ययेभ्यः अपि तत्र कालवाचकेभ्यः एतादृशाः प्रत्ययाः भवितुम् अर्हन्ति। यथा श्वस्तनं ह्यस्तनं परह्यस्तनं सायन्तनं तत्तु उक्तमेव। एवं किल प्रातस्तनं तत्र एवं रीत्या अस्माभिः ट्युटिलोः प्रवृत्तिः अपि च अनादेशे सति तुडागमे सति रूपाणि साधयितुं शक्यन्ते। समीचीनम्। इदानीं प्रकृते वार्तिकमेकं पठ्यते। तद्धि वार्तिकं भवति एवं। तत्र इत्थं वार्तिकं वर्तते चिरपरुत्परारिभ्यस्नो वाच्यः इति वार्तिकं। कः तस्य वार्तिकस्य अर्थः इति चेत् आदौ वार्तिकस्य पदपरिचयं प्राप्नुमः। चिरपरुत्परारिभ्यः पञ्चमी विभक्तेः एकवचनं बहुवचनं भवति। त्नः त् न त्न इति प्रत्ययः त्नौ वाच्यः। तत्र त्नो वक्तव्यः इत्यस्ति। वक्तव्यः अर्थात् तत् प्रथमान्तं वर्तते। त्नः इति अपि प्रथमान्तं वर्तते। चिरपरुत्परारिभ्यः इत्यस्य विग्रहः चिरञ्च परुच्च परारिश्च। व्याख्याता पश्यन्तु विभज्य कथयन् अस्ति पश्यन्तु। चिर परुत् परारि एभ्यः त्न प्रत्ययः इत्यर्थः। नाम त्न प्रत्ययः भवति इत्यर्थः। एवं किल कथयति तत्र साधयति उदाहरणं साधयति। किम् चिरत्नम् इति आदौ मूले कथयति। चिरत्नं नाम प्राचीनकालसम्बद्धम् अथवा प्राचीने काले भवम् इति। चिराय भवम् इति विग्रहः तत्र क्रियते। किं कथयति व्याख्याता इति अग्रे पश्यामः। ट्युटिलोरेव प्राप्तयोः वचनम् इति। ट्यु अपि च ट्युल् प्राप्तः आसीत्। कुतः? तत्र चिरशब्दः पठितः इति कारणं सायं चिरम् इति। अपि च मान्तत्वमपि प्राप्तं भवति स्म। प्राप्तयोर्वचनं कथयति त्नप्रत्ययपक्षे मान्तत्वं न भवति इति। त्नप्रत्ययः अत्र क्रियते इति कृत्वा मान्तत्वमपि चिरशब्दस्य न भवति। कुतः? ट्युट्युलाभ्यां तस्य सन्नियोगशिष्टत्वात्। ट्युल्भ्याम् इति वक्तव्यं व्याख्यात्र वस्तुतः। अकारः उच्चारणार्थः स्वीकृतः वा इति भाति। यतः ट्युल् इति प्रत्ययः खलु। यतः हल् शब्दस्य पञ्चमी द्विवचने किमुच्यते? हल्भ्याम् इति खलु उच्यते। हलाभ्याम् इति तु न उच्यते किल।
अतः ट्युल्भ्याम् इति वक्तव्यं वस्तुतः। भवतु लेखनदोषः अथवा सौकर्यार्थं व्याख्यात्रा अकारः उच्चारणार्थः स्वीकृतः वा इति वा तत्र अस्माभिः बोद्धव्यं। समीचीनम्। आं तर्हि तत्र किमुच्यते, नाम प्रकृते त्नप्रत्ययः यदि कृतः तर्हि तु मान्तत्वं न भवति। कुतः? ट्युप्रत्ययसंनियोगे अथवा ट्युल्प्रत्ययसंनियोगशिष्टत्वे वा एव तस्य प्रवृत्तिः भवति इति। कस्य? मान्तत्वस्य। नाम चिर इति शब्दः मान्तत्वेन तदैव पठ्यते, न तु न च अन्यथा। तर्हि का स्थितिः? चिरत्न, ततः चिरत्न सु अं पूर्वरूपादिकं विधाय चिरत्नम् इति रूपं सिद्धं भवति। एवं खलु? अग्रे कथयति किं? परुदिति परारीति च अव्ययं पूर्वस्मिन् पूर्वतरे च वत्सरे क्रमाद् वर्तते इति। नाम पूर्वस्मिन् वत्सरे इत्यस्मिन् अर्थे परुत् इति अव्ययं भवति। पूर्वतरे वत्सरे परारी इति भवति। पश्यन्तु, एतद् मया मम मातृभाषा स्मर्यते। तत्र परु इत्यपि वर्तते, साक्षात् इत्थमेव उपयुज्यते परु। यद्यपि अत्र परुत् इति अस्ति, तत्र परु इति। अपि च ततः अपि विगतवर्षाय परार् इति वदन्ति, तत् परारी इत्यतः एव आगतं। तर्हि तत्तद् भाषासु अपि कथं संस्कृतं विलसति इति वयं इतः एव ज्ञातुं शक्नुमः यदा संस्कृतं पठामः। अस्तु, तर्हि गतवर्षस्य यद्भवति तदुच्यते परुत्नम् इति। तर्हि परुद्भवम् इति विग्रहः परुत् इति शब्दात् चिरपरुत्परारिभ्यस्त्नो वक्तव्यः इति तत्र कश्चन न इत्यनेन वार्तिकेन तत्र त्नप्रत्ययः परुत्न सुप्रत्ययः अं पूर्वरूपादिकं विधाय परुत्नम् इति रूपं सिद्धं भवति। परारी इति वर्तते। तर्हि परारी इति अव्ययम् अपि तत्र नाम इदं गतवर्षादपि प्राक्तनं वर्षं यत् तस्य कृते परारी इत्युच्यते। तर्हि परारी इति अव्ययात् चिरपरुत्परारिभ्यस्त्नो वक्तव्यः इत्यनेन वार्तिकेन त्नप्रत्ययः परारित्न सु अं पूर्वरूपादिकं विधाय परारित्नम् इति रूपं सिद्धं भवति। एवं किल? अतः एतावान् विशेषः अस्मिन् अनयोः पदयोः भवति। अग्रे उच्यते, अग्रे पुनः वार्तिकम् अत्र वर्तते, अग्रादिपश्चाड्डिमच् इति। तत्र वार्तिकस्य अर्थः भवत्येवं, आदौ पदविभागं पश्यामः। व्याख्याता कथयति वार्तिकमिदं नाम इदं वार्तिकं वर्तते। अग्रादिपश्चात् इति पञ्चमी विभक्तेः एकवचनं भवति। डिमच् इति प्रथमान्तम्, अग्रश्च आदिश्च पश्चश्च एतेभ्यः शब्देभ्यः डिमच् इति प्रत्ययः भवति। तर्हि कथं? समाहारद्वन्द्वः खलु अत्र वर्तते, अतः एव एकवचनं श्रूयते, अग्रादिपश्चात् इति। एवं किल? कथयति व्याख्याता, वार्तिकस्य अर्थं कथयति किम्? अग्र आदि पश्चात् एभ्यः डिमच् स्यात् इत्यर्थः। नाम डिमच् इति प्रत्ययो भवति इत्यर्थः। एवं खलु? तत्र अग्रशब्दस्य उदाहरणं दत्तं मूले अग्रिमम् इति। अग्रे भवम् इत्यस्मिन् विग्रहे इति विग्रहे अग्रे इति सप्तम्यन्तात् डिमच् प्रत्ययः। डिमचः इम इति अवशिष्यते। डकारस्य इति संज्ञा भवति, चकारोऽपि गच्छति। इम
किमवशिष्यते? अग्र इम प्रकृते डित्वात् टेः इत्यनेन सूत्रेण अग्र इति शब्दे अकारस्य लोपः भवति। अग्र इम अग्रिम सु अं पूर्वरूपादिकं विधाय अग्रिमम् इति रूपं सिद्धं भवति। एवं खलु? यद्यपि प्रकृते अग्रिम नाम तद् वार्तिकम् अस्ति खलु, अग्रिम पश्चाड्डिमचः नैव अग्रा आदि पश्च इति वर्तते खलु। डिमचि डित्करणस्य प्रयोजनं द्रष्टव्यं, यतः तत्र डिमचः अनुबन्धलोपात् इम इति खलु अवशिष्यते। अयञ्च प्रत्ययः अजादिः स्वादिरपि, अतः भत्वात् किं तत्र अग्रशब्दे विद्यमानस्य अकारस्य लोपः न स्यात् वा इति जिज्ञासा जायते। एवं खलु? परन्तु डित्करणस्य प्रयोजनं कदाचित् अग्रिमे उदाहरणे स्यात्, द्रक्ष्यामः। भवतु नाम सर्वान्ते चिन्तनं कुर्मः, आदौ रूपसिद्धिं कृत्वा आगच्छामः समग्रामपि। अग्रे कथयति, अग्रे किम् उदाहरणं दत्तं मूले? आदिमम् इति। आदौ भवम् इति विग्रहः। तत्र आदि इति सप्तम्यन्तात् अग्रादिपश्चात् डिमच् इत्यनेन वार्तिकेन डिमच् इति प्रत्ययः इम इति अवशिष्यते। आदि इम टी संज्ञकस्य इकारस्य लोपः भवति। आद इम आदिम सु अं पूर्वरूपादिकं विधाय आदिमम् इति रूपं सिद्ध्यति। पश्च इति मया उक्तं खलु पूर्वं। न न न न तथा न, पश्चात् इति अस्ति तत्र। अग्रादिपश्चात् इति खलु। अग्रादिपश्चात् डिमच्। तर्हि तु अग्रादिपश्चात् इति यत् पदं वर्तते तद् पदं लुप्तपञ्चमीकं ग्राह्यम्। अतः विग्रहे किञ्चित् अवधानं कुर्वन्तु। अग्रश्च आदिश्च पश्चात् च, अग्रादिपश्चात् इदं लुप्तपञ्चमीकं ग्राह्यम् इति भाति। यतः प्रयोगः कः साधनीयः? पश्चिमम् इति प्रयोगः साधनीयः वर्तते। कथं तत्र विग्रहः? पश्चाद्भवम् इति उदाहरणं। तर्हि अग्रादिपश्चात् डिमच् इति वार्तिकेन डिमच् इति प्रत्ययः भवति। एवं किल? डिमचि चकारस्य इति संज्ञा, डकारस्यापि संज्ञा इम इति अवशिष्यते। का स्थितिः? पश्चात् इम, एवं खलु? पश्चात् इम इत्यवस्थायामेव तत्र अस्माभिः तत्र पश्चात् इत्यत्र यः टिभागः अस्ति खलु श्रूयमाणः, आत् इति, तस्य लोपः अत्र कर्तव्यः। तदर्थं प्रकृते एष तु कथयति कः? व्याख्याता। किम्? अव्ययानां भमात्रे टिलोपः इति। नाम तत्र पश्चात् इति अस्ति किञ्चन अव्ययम्, अतः तस्य भसंज्ञा लब्धा चेदेव तत्र भमात्रे सत्येव तत्र टिलोपः भवति इति तेन उच्यते। परन्तु तेन यदि टेर्लोपः अत्र उच्येत तर्हि डित्करणस्य प्रयोजनं किम्? डित्करणस्य प्रयोजनं तु अहं चिन्तयामि गत उदाहरणद्वये अपि नास्ति। कुतः? यतः अजादिप्रत्ययः इमच् डिमच् इति, तस्मिन् परतः यस्य चैत्यनेन एव अकारस्य इकारस्य नाम अग्र इत्यत्र अन्ते विद्यमानस्य अकारस्य, आदि इत्यत्र च अन्ते विद्यमानस्य इकारस्य लोपः खलु स्यात्, वा न वा? तर्हि अग्र इम तर्हि प्रकृते अपि
यदि अव्ययानां भमात्रेटि लोपः इत्यनेनैव लोपः सम्पन्नः तर्हि डित्करणस्य प्रयोजनं किम्? अतः टेः इत्यनेन लोपः वक्तव्यः। तथा चेत् भवन्तः चिन्तयेयुः यत् अव्ययानां भमात्रेटि लोपः इत्यस्य किं तर्हि इत्यस्य किं प्रयोजनम्, अस्य अत्र प्रवृत्तिः कुतः न इति चेत् तस्य तु अस्माभिः पूर्वम् अनित्यता प्रतिपादिता एव वर्तते, ज्ञाता एव च वर्तते। अव्ययानां भमात्रेटि लोपः क्वचित् प्रवर्तते, क्वचित् न प्रवर्तते। अत एव आरातीयः, शाश्वतीयः इत्यादीनि रूपाणि सिद्ध्यन्तीति ससिद्धान्तम् अस्माभिः पूर्वं प्रतिपादितमासीत्, भवन्तः स्मरेयुः इति अहं भावयामि। एवं किल? तर्हि प्रकृते वस्तुतः तर्हि डित्करणं प्रकृते अव्ययानां भमात्रेटि लोपः इत्यस्य अनित्यत्वस्य ज्ञापकं स्यात्। अतः टेः इत्यनेन लोपः वक्तव्यः इति भाति। अन्ये व्याख्यातारः तत्र टेः इत्यनेनैव लोपम् आश्रयन्तः सन्ति। अतः अत्र किञ्चित् अवधानं कर्तव्यम्। अन्यथा डित्करणं तत्र प्रयोजनं न भजेत इति अस्ति तत्र विशेषः बहु नाम। अग्रे मूले किम् अस्ति तत् पश्यामः। आं तर्हि पश्चिमम् इति रूपं साधितं खलु। पश्चात् इतर आत् इति गतं पश्चिम सु अं पूर्वरूपं पश्चिमम् इति सिद्धं भवतु। अग्रे अत्र वार्तिकम् अस्ति, तद् वार्तिकं पश्यामः। तच्च भवति एवम् अन्ताच्च अन्तात् इति पञ्चमी, च इति अव्ययम्। सम्यक् व्याख्याता कथयति इदमपि वार्तिकं, नाम इदमपि वार्तिकम् अस्ति इति। सम्यक् तत्र उच्यते अन्त इति शब्दात् शैशिकेषु, नाम शैशिकः डिमच् इति प्रत्ययः भवति। नाम चकारग्रहण अस्मिन् वार्तिके च ग्रहणात् गतवार्तिकात् डिमचः अनुवर्तनं भवति अथवा डिमचः ग्रहणं भवति। अतः अन्त इम अन्ते भवम् इत्यादिषु अर्थेषु अन्तशब्दात् डिमचि अन्त इम, अन्त इम टिलोपे सति अथवा अलोपे सति अन्त इम, अन्तिम सु अं पूर्वरूपादिकं विधाय अन्तिमं, पुल्लिङ्गे अन्तिमः, स्त्रीलिङ्गे अन्तिमा, एवमेव अन्येषामपि रूपाणां तत्तद्लिङ्गे विशेषानुसारं रूपम् अस्माभिः अवगन्तव्यम्। सम्यक् इति अयं विशेषः अन्ताच्च इति वार्तिकगतः। तदधुना अग्रे सूत्रम् इदानीम् अस्माभिः पठ्यते। तच्च सूत्रं भवति इत्थं, नाम सायञ्चिरं प्राह्णे इति त्रयोविंशं सूत्रं किल। इदं सूत्रं साक्षात् ततः अग्रिममेव सूत्रं, तत्रैव तस्मिन्नेव अध्याये तस्मिन्नेव पादे किमुच्यते, विभाषा पूर्वाह्णापराह्णाभ्याम् इति। विभाषा इति प्रथमान्तं पदं, पूर्वाह्णापराह्णाभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं पदं भवति। कथं विग्रहः, पूर्वाह्णश्च अपराह्णश्च पूर्वाह्णापराह्णौ ताभ्यां पूर्वाह्णापराह्णाभ्याम् इतरेतरयोगद्वन्द्वसमासोऽत्र भवति। सम्यक् इति पदपरिचयः। व्याख्याता किं कथयति, पक्षे ठञ् साक्षात् सूत्रार्थं प्रविष्टवान्। किं किम् अत्र अनुवर्तते तदपि चिन्तयामः। सायञ्जिनं ब्राह्णे व्रगेभ्यवेभ्यश्च्युटिलौ तुट् च इत्यस्मात् सूत्रात् च्युटिलौ तुट् च अनयो एतेषाम् अनुवर्तनं भवति। कालाठ्ठञ् इत्यस्मात् कालात् इति कालाभ्याम् इति द्विवचनान्ततया अनुवर्तते। तत्र समर्थानां प्रथमाद्वा शेषे ज्ञाप्रातिपदिकात् तद्धिताः प्रत्ययः परश्च एतत् सर्वमपि प्रकृते लभ्यते, अनुवर्तते। समीचीनम्। पक्षे ठञ् नाम मूले सूत्रार्थः अस्माभिः अधुना द्रष्टव्यः। सम्यक् किं कथयति मूले इति चेत् तत् पश्यन्तु।
आभ्यां ट्युटिलौ वा स्तः। आभ्यां नाम काभ्यां? पूर्वाह्णापराह्णाभ्याम् इत्यर्थः। ट्युप् प्रत्ययः ट्युल् प्रत्ययश्च वा स्यात् नाम विकल्पेन भवति इति। तयोस्तुट् च, तयोः तुडागमोऽपि भवति इत्यर्थः। सम्यक्। पक्षे ठञ् नाम पक्षे ठञ् अपि भवति इति कथयति, तत्र कथयति व्याख्याता। किं तथा सति न तुट् नाम ठञ् यस्मिन् पक्षे भवति तत्र तुट् न भवति। कुतः? तस्य ट्युटुल्भ्याम् अत्र सम्यक् प्रयुक्तवान्। पश्यन्तु, उपरि ट्युटाभ्याम् इति तत् सः लेखनदोषः एव इत्येव वक्तव्यम्। अत्र किं कथयति? तस्य ट्युटिल्भ्याम्, अत्र सम्यक् अस्ति। उत्तमम्। अस्तु, किं तर्हि अग्रे पश्यामः। नाम कुतः ठञः पक्षे तुड् न भवति? न ठञः कुतः तुण् न भवति? नाम तुडागमः कुतः न भवति इति चेत् तस्य ट्युटिल्भ्यां सन्नियोगशिष्टत्वात्। नाम ट्युप् प्रत्ययस्य अथवा ट्युल् प्रत्ययस्य योगे सत्येव तत्र भवति, नाम तुडागमः, नान्यथा इति। समीचीनम्। अस्तु, किमुदाह्रियते तत् पश्यामः। उपरि पश्यन्तु। पूर्वाह्णे तनम् अपराह्णे तनम् इति। तर्हि कथं विग्रहः इति चेत् पूर्वाह्णे भवम् इति खलु विग्रहः। तर्हि पूर्वाह्णे भवम् इत्यस्मिन् अर्थे तत्र पूर्वाह्णी इति सप्तम्यन्तात् विभाषा पूर्वाह्णापराह्णाभ्याम् इत्यनेन सूत्रेण ट्यु अपि च ट्युल् प्रत्ययः यु अवशिष्यते। तस्य अनादेशः तुडागमः तन इति आगच्छति। सम्यक्। तत्र कथयति मूले किं घकालतनेषु इत्यलुकु। न, घकालतनेषु कालनाम्नः इत्यनेन अलुक् भवति, सप्तमेन लुप्यते इति। एवं खलु। अतः पूर्वाह्णे तन सु अं पूर्वरूपं पूर्वाह्णे तनम्। एवमेव अपराह्णे तनम् इत्यपि अपराह्णे भवम् इत्यस्मिन् अर्थे तत्र ट्युल् अनादेशे तत्र तुडागमः, अपराह्णे घकालतनेषु कालनाम्नः इत्यनेन अलुक्, अपराह्णे तनम् इति रूपं सिद्धं भवति। सुप्रत्ययः अं पूर्वरूपादिकं विधाय अपराह्णे तनम् इति, अपि च पूर्वाह्णे तनम् इति रूपद्वयं लभ्यते इत्यर्थः। सम्यक्। अग्रे कथयति मूले पश्यन्तु। पूर्वाह्णः सोढः अस्य इति विग्रहे तु पूर्वाह्णतनम् अपराह्णतनम् इति। नाम पूर्वाह्णः सोढः अस्य इत्येवं रीत्या यदि विग्रहः तत्र विवक्षितः, एवं रीत्या वा तत्र यदि विग्रहं कुर्मः तदस्य सोढं, तर्हि तु तत्र घकालतनेषु कालनाम्नः इत्यस्य प्रवृत्तिः न भवति। अतः तत्र अर्थभेदः। एवं खलु। नाम पूर्वाह्णे विद्यमानः कालः सः सोढव्यः अस्ति यदि इति अर्थः यदि, तर्हि तत्र सप्तम्याः अलुक् प्रसङ्गः नास्ति। अतः पूर्वाह्णतनम् अपराह्णतनम् इत्येव रूपं तत्र भवति। तत्र लुकः प्रसक्तिरपि न भवति इति। सम्यक्। एवं ठञः पक्षे अपि खलु उदाहरणं वर्तते, वा न वा? पूर्वाह्णे भवम् इत्यस्मिन् अर्थे तदेव पक्षे ठञ् इत्युक्तं खलु। नाम ट्युटुलौ तु विकल्पेन एव भवतः, तत्सन्नियोगशिष्टः एव च तुडागमः भवति। अपरस्मिन् पक्षे ठञ् इत्यपि भवति खलु। अतः तत्र किं रूपम् इति चेत् अग्रे उक्तं पौर्वाह्निकं
तर्हि पूर्वाह्णे भवम् इत्यादिषु अर्थेषु पूर्वाह्न अथवा अपराह्णे भवम् इत्यादिषु अर्थेषु भवाद्येषु अर्थेषु अथवा जाताद्येषु अर्थेषु अपराह्नशब्दात् ठञ् प्रत्ययः उभयत्र आदिवृद्धिः पूर्वाह्न इत्यत्र पौ इति भविष्यति अपराह्न इत्यत्र आरम्भे आ इति भविष्यति अतः पौर्वाह्न इक आपराह्न इक भत्वात् अकारलोपः उभयत्रापि पौर्वाह्न इक पौर्वाह्निक एवमेव आपराह्निक उभयत्र सुप्रत्ययः तस्य स्थाने अं पूर्वरूपादिकं विधाय पौर्वाह्निकम् आपराह्निकम् इत्यादीनि रूपाणि तत्र सिद्ध्यन्ति। तर्हि पश्यन्तु अस्माभिः अत्र त्रिविधानि रूपाणि दृष्टानि। पूर्वाह्णतनम् अपराह्णतनम् इत्यत्र ईषद् अर्थभेदः तावदेव। एवञ्च पूर्वाह्णेतनम् अपराह्णेतनं पूर्वाह्णतनम् अपराह्णतनं पौर्वाह्निकम् आपराह्निकम् इति इमानि रूपाणि तत्र दृष्टानि। समीचीनम्। कथयति तदेवं राष्ट्रावारपाराद्घकौ इत्यारभ्य एतदन्तैः सूत्रैः राष्ट्रादिप्रकृतिविशेषेभ्यः घादयः प्रत्ययविशेषाः अनुक्रान्ताः। एवं खलु राष्ट्रावारपाराद्घकौ इत्यतः आरब्धमासीत्। एतदन्तैः सूत्रैः नाम विभाषा पूर्वाह्णावराणाभ्याम् इति एतावत्पर्यन्तैः सूत्रैः राष्ट्रादिप्रकृतिविशेषेभ्यः नाम तत्र प्रकृतयः परिगणिताः घादयः प्रत्ययविशेषाः च तत्र अनुक्रान्ताः नाम उक्ताः अथवा विहिताः अथवा तत्र तेषां विधानम् अस्माभिः दृष्टम्। कथयति अथ तेषां प्रत्ययानाम् अर्थविशेषान् प्रकृतीनां च विभक्तिविशेषान् दर्शयितुम् उपक्रमते। इतः परम् इदानीं ये प्रत्ययाः पूर्वं पठिताः तेषाम् विशिष्टाः अर्थाः अधुना इतः अग्रे वक्ष्यन्ते। अतः एव उच्यते खलु नाम जाताद्यर्थे नाम शैशिकाः इमे जातादयः तत्र आदिशब्देन अन्येपि के अर्थाः ते अधुना वक्ष्यन्ते। कथयति अथ तेषां प्रत्ययानाम् अर्थविशेषान् प्रकृतीनां च विभक्तिविशेषान् याश्च प्रकृतयः पूर्वं पठिताः ताभ्यः काः विभक्तयः भवितुम् अर्हन्ति इति एतञ्च अपरं विषयं दर्शयितुम् अथवा तान् विशेषान् दर्शयितुम् इदानीम् उपक्रमते नाम अधुना अत्र आरभते ग्रन्थकारः इति। यद्यपि सूत्रक्रमानुसारेण एव एषः सर्वमपि कथयन्नस्ति परन्तु युक्त्या अधुना उच्यमानं वर्तते इत्यर्थः। एवं किल। तर्हि किं कथयति तत्र जातः इति सम्यक् अपि च शैशिकप्रकरणस्य आरम्भे भवन्तः स्मरेयुः सर्वमिदम् अस्माभिः चिन्तनं कृतं। तत्र राष्ट्रावारपाराद्घकौ इत्यतः इदानीं तत्र जातादिषु अर्थेषु प्रत्ययाः वक्ष्यन्ते इति प्रकृतयश्च वक्ष्यन्ते तेषाम् अर्थाः ताभ्यः प्रकृतिभ्यश्च विभक्तयः च के भविष्यन्ति तत्तु अग्रे एव वक्ष्यन्ते इति तस्य इदानीं नाम पूर्वम् उक्तानां प्रकृतीनां प्रत्ययानां च अर्थाः विभक्तयश्च काः के अर्थाः वा भविष्यन्ति तदधुना इदानीम् आरभ्यते। समीचीनम्। उच्यते तत्र सूत्रं वर्तते अग्रे सूत्रं वर्तते एवं तत्र जातः इति। समीचीनम्। तत्र इति अव्ययं भवति। जातः इति प्रथमान्तं। सम्यक्। तत्र प्रकृतसूत्रं प्रति समर्थानां प्रथमाद्वा प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः प्राग्दीव्यतोण् शेषे इत्यादिकं सर्वमपि लभ्यते। एवं किल।
न तत्र इति प्रकृते सप्तम्यन्तस्य अनुकरणं वर्तते। तत्रापि लुप्तपञ्चमीकम् अव्ययम् इदं वर्तते। एवं खलु, न तत्र इति अव्ययं वर्तते, विशेषेण तत्र सप्तम्याः अर्थः तत्र द्योत्यते। जातः इति प्रथमान्तमिति तु उक्तमेव। सम्यक्। किं कथयति व्याख्याता? सप्तमी समर्थात् इति सूत्रार्थं पश्यामः। मूले किमुक्तं? तत्र सप्तमी समर्थात् जाते इत्यर्थे अणादयः घादयश्च स्युः। अणादयः नाम तदेव, तत्र प्राग्दीव्यतोण् इति उत्सर्गोऽपि अत्र सम्बध्यते किल, तेन दीव्यते खनचेतीतम् इत्यतः पूर्वं विशेषेण विहिताश्चेत् घादयः भविष्यन्ति, विशेषेण न विहिताश्चेत् अणादय एव भविष्यन्ति। घादयः नाम राष्ट्रावारपाराद्खगौ इत्यतः आरभ्य एतावत्पर्यन्तं ये उक्ताः ट्युट्युलन्ताः, ठयन्ताः, ठयन्ताश्च, एवं खलु। अतः किमुक्तं? सप्तमी समर्थात् नाम सप्तम्यन्तात् पदात् इत्यर्थः। तत्र सामर्थ्यमपि स्यात्। सामर्थ्यम् उभयविधम् अत्र स्मर्तव्यम् अस्माभिः। समर्थः पदविधिः इत्यपि समर्थानां प्रथमाद्वा इत्यत्र उक्तमपि, एवं खलु। अणादयः घादयश्च स्युः इति व्याख्याता किं कथयति तत् पश्यामः। सप्तम्यन्तात् कृतसन्धेरित्यर्थः। आम्, एतेन तदेव समर्थानां प्रथमाद्वा इत्यत्र उक्तं सामर्थ्यमेव स्वीकृतं वर्तते। यद्यपि अपरम् अपि स्वीकर्तव्यं, तत्तु अस्ति एव, तस्य तु सर्वत्र तत्र वृत्तिः भविष्यत्येव, यत्र पदसम्बन्धी विधिः अस्माभिः अनुष्ठास्यते। समीचीनम्। किमुक्तं? सप्तम्यन्तात् कृतसन्धेः, तत्र समर्थानाम् इत्यस्य अर्थः सामर्थ्यम् इत्यस्य परिनिष्ठितत्वम् इति अर्थः खलु पठितः। परिनिष्ठितत्वं नाम कृतसन्धिकार्यत्वम् इति अर्थः खलु पठितः। एवं किल। ततः अग्रे कथयति, तत्र इत्यनेन सप्तम्यन्तस्य एव प्रथमानिर्दिष्टत्वात् इति भावः इति। प्रथमं पदं सूत्रे किं वर्तते? समर्थानां प्रथमाद्वा इति खलु उच्यते। प्रथमं पदं किं? तत्र त्रल् प्रत्ययः सप्तम्यर्थे वस्तुतः विधीयते, नाम सप्तम्यास्त्रल् इति, एवं खलु। तत्र सप्तम्यर्थः नाम त्रल् अर्थात् सप्तम्यर्थः इति भवति। अतः सप्तम्यन्तस्य एव प्रथमानिर्दिष्टत्वात् इति भावः, नाम सप्तम्यन्तात्। तत्र विभक्तिः अत्र का जाता? सप्तम्यन्तं पदं किमपि ग्राह्यं, तस्मात् जातः इत्यस्मिन् अर्थे अणादयः घादयश्च एते प्रत्ययाः भवन्ति इति विवेकः। कथयति अणादय इति व्याख्याता अग्रे किं कथयति तत् पश्यामः। अपत्यादिविकारान्तार्थसाधारणाः इत्यर्थः। तदेव अपत्यादिविकारान्तार्थसाधारणेषु एकः महोत्सर्गः पठितः खलु, अण् इति, प्राग्दीव्यतोण्। एवं किल। ते गृह्यन्ते इति। घादयः इति कथयति, नाम साधारणः नाम उत्सर्गप्रत्ययाः अपि गृह्यन्ते, विशेषेण ये उक्ताः सन्ति ते अपि गृह्यन्ते। ते के? कथयति घादय इति, नाम मूले उक्तं खलु घादयः च इति उक्तं खलु, घादयश्च स्युः इत्युक्तं खलु। कथयति राष्ट्रावारवार इत्यादिभिः विशेषविहिताः इत्यर्थः, नाम एतैः विशेषतया विहिताः सन्ति, तेऽपि गृह्यन्ते इत्यर्थः। समीचीनम्। अतः अयम् अर्थः इदानीम् अस्य सूत्रस्य वर्तते। अत्र यद्यपि पूर्वमेव साधितानि यानि उदाहरणानि तानि एव अत्र अस्माभिः द्रक्ष्यन्ते। कुतः? यतः अर्थविशेषः एव अत्र पठ्यमानः अस्ति इति कृत्वा, विभक्तिनिर्देशोऽपि पठ्यमानः वर्तते इति कृत्वा। भवतु नाम अग्रिमानि उदाहरणानि अग्रे द्रक्ष्यन्ते। तावता वयम्
अद्य तावत् वयम् अस्य पाठस्य अत्रैव समारोपं कुर्मः। मङ्गलं भवति मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च शैशिकेषु तद्धितेषु शैशिकप्रकरणस्य अस्य षोडशः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।